भक्तामरप्रणतमौलिमणि दलित दलितपापत वितानं सम्यक् प्रणम्य प्रणम्यजिनपादयुगं युगादावालम्बनं भवजले पतताञ्जनानां यसंस्तुतसकलवाङ्मय तत्त्वबोधादुर्बुद्धबुद्धिपटुभि सुरलोकनाथे स्तोत्रे जगत्रितयचेत्त हरे रुदा हरितोषेखिलाहमपि तं प्रथमं जिनेन्द्रम् बुद्ध्या विनापि विबुधा चिदपादपीठस्तोतु समुद्रतमतेर्विगतत्र पोहम् बालं विहाय जलसंस्थितमिन्दुभिम्बमन्यकयिषति जनस्रहीतुं वक्तुं गुणानगुणसमुद्रशशाङ्ककान्तकष्टे क्षमसुरगुरु प्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनो धृतनक्रचक्रं को वातरीतुमलमम्बुलिधिभुजाभ्यम् सोऽहं तथापि तव भक्तिवशान्मुनि स कर्तुस्तवं विगतशक्तिरपि प्रवृत्त प्रीत्यात्मवीर्यमविचार्य मृगो मृगेन्द्रं नाभेति किं ऋजसि सोपरिपालनार्थम् अल्पश्रुतं श्रुतवता पर्यासदामत्वद्भक्तिरेव मुखरीकुरुते बलान्मं यत्कोकिल किलमधौ मधुरं विरोधीतचारुचाम्रकलिकानिकरे केतु त्वत्संस्तवे न भव सन्तति सनिबधं पापं क्षणात्यक्षयमुपैति शरीरभाजम् आक्रान्तलोकमलिनीलमशेषमासुसूर्यासु दीनमिव सावरमन्धकारम् मत्वेति नाथ तव संस्तवनं मयेदमारभ्यते तनुधियापि तव प्रभावत् ચેતો હરી સતી શતાનલી દલમુક્તા ફલધુતિમુપૈતિ નંદ બિંદુ આસ્તાવ સ્તવનમસ્તમસ્ત દોષતા પી જગતા દુરીતા નિયંત્રી દૂરે સહસ્રકિરણ કુરુ પ્રભૈવ પદ્મા કરેશું જલજાની વિકાશ માયી નાત્યદભુત ભુવન ભૂષણભૂતનાથ ભૂતે ગુણે ભુભવિષુવંત तुल्या भवन्ति भवतो ननु ते न किं वा भूत्या करोति दृष्ट्वा भवन्तमनिमे सविलोकनीयं नान्यत्रतुः समुपयार्तिजनस्य चक्षु पीत्वा पय शशिखर दुतिदुग्धशीं दुक्षारं जल जलनिधे रसितु ये शान्तरागरुचिभि परमाणुभिः स्वं निर्मापित श्रीभुवने कललामभूत् तावन्त एव खलु ते प्रणवपृथ्वी व्यायाते समानमपरं नैरूपमस्ति वक्त्रं क्व ते सुरनरोरघनेत्रहारिनीशेषनिर्जितजगत्रितयोपमानं बिम्बं कलङ्कमलिनं क्व साकरस्य यद्वासरे भवति पाण्डुकला सकल्पम् सम्पूर्णमण्डलशशाङ्कलाकलापशुभ्रागुणाः श्रीभुवनम् तव लङ्घयन्ति ये संस्कृता श्रीजगदीश्वरनाथमेकम् कष्टा निवारयति सञ्चरतो यथेष्टम् चित्रम् किमत्र यदि ते त्रिदशाङ्गनाभिनीतम् मनागपि मनो नविकारमार्गम् कल्पात कालमता चले न कि मंदरादृशिखर चलित कदाचि नेर्दोमवर्तिरपवर्जितैलपूरा प्रकटी प्रकटीकोशि गम्यो न जातु मरुता चलिता चला न दीपोपरस्तम जगत जगत् नास्तम् कदाचिदुपयासि न राहु गम्य स्पष्टीकरोषि सहसायुगप जगन्ति नाम्बोदरो दरनिरुद्धमहाप्रभावसूर्यातिशायि महिमा श्रीमुनीन्द्रलोके नित्योदयं दलितमोहमहान्धकारं गम्य न राहुवदनस्य न विभ्राजते तव मुखाब्जमनल्पकान्ति विद्योतय जगदपूर्वशशाङ्कबिम्ब किं सर्वरिषु सुससिनानि विवस्वता वायुष्मन्मुखेन्दुदलितेषु तमस्सु नाथं निष्पन्नशालिवनशालिनि जीवलोके कार्यं कियं जलधरे जलभारनम्रे ज्ञानं यथा त्वयि विभाति कृतावकाशं नैवं तथा हरिहरादिषु नायकेषु तेजस्पुरन्मनिषु याति यथा मह त्वं नैवं तु काञ्चसकले किरणाकुलेऽपि मन्ये वरं हरिहरादय एव द्रष्टा द्रष्टेषु येषु हृदयं तवितो समेति किं विक्सितेन भवता भुव्येन नान्यकर्षिमनु हरतिनाथभवान्तरेऽपि स्त्रीणाशतानि शतसो जनयन्ति पुत्रा नान्यासुतं त्वदुपमं जननी प्रसुता सर्वादिशो दधति भानि सहस्ररस्मि प्राचेऽवधि जनयति स्फुरदं सुजालं त्वा माममन्ति मुनय परमं पुमा समादित्यवर्णममलं तमस परस्तात् त्वामेव सम्यगुपलभ्य जयन्ति मृत्यो नान्य शिव शिवपदस्य मुनीन्द्रपन्था त्वाम वयं विभुमचिन्मयसंख्यमादं ब्रह्माणमीश्वरमनन्तमनङ्गकेतुं योगीश्वरं विदितयोगमनेकमेकम्नानस्वरूपमलं प्रवदन्ति सन्त बोद्धस्त्वमेव विभुताश्चित् बुद्धिबो जात्वा शङ्करो शिभुवनत्रयशङ्कर त्वात् दाताशीधीर शिवमार्गविधिर्विदानात्यत्वं तमेव भगवन् पुरुषोत्तमोऽसिभ्यं नमः श्रीभुवनातिहराय नाथ तुभ्यं नम क्षितितलामलभूषणाय तुभ्यं नमः श्रीजगतः परमेश्वराय तुभ्यं नमो जिनभवोदतिशोषणाय को विस्मयो त्रयदीनामगुणैरसे से त्वं संस्कृतो निरवकाशतया मुनीश दोषे रूपातविधाश्रयजातगर्वे स्वप्नान्तरेऽपि न कदाचिदपि सितोऽसि उच्चैरसोकतरुसंस्कृतमुन्मयो कमाभातिरूपममलं भवतो नितातम् स्पष्टोलसत्किरणमस्ततमो वितानं बिम्बं रवेरिव पार्श्ववर्ति सिंहासने मणिमयूखसिका विचित्रे विभ्राजते तव वपु कनकावदातं बिम्बं वियदृसदनसूलतावितानं तुङ्गोदयादृशिरसिव सहस्ररश्ने कुन्दावदात चलचामरचारुषोबं विभ्राजते तव वपु कलधौतकान्तं शशाङ्क शुचि निर्झरवारिधार मूर्छेस्तिरे विवशान्त कौबं क्षत्रयं तव विभाति शशाङ्ककान्त स्थितं स्थगितभानुकर प्रतापं मुक्ताफल प्रख्यापय त्रिजगत् परमेश्वर त्वम् गम्भीरतारवपूरितदिग्विभाग श्रैलोक्यलोकशुभसङ्गमभूतिदक्ष सधर्मराजशयघोषणघोषक संख्ये दुन्दुभिध्वनतितेयश सप्रवादि मन्दारसुन्दरन मेरुसुपादिजात सन्तानकादि कुसुमोत्करभृष्टिरुद्धा ोदबबिन्दुसुभमन्दमरुत्प्रपाता दिव्या दिव पतति ते वसाततिर्वाक् सुपत्प्रभावलय भूरिविभा विभोस्ते लोकत्रय रोदद्दिवा, धृतिमाक्षिपन्ति रोददिवाकरनिरन्तरभूरिसङ्ख्या दीप्त्या जयत्यपि निशामपि स्वर्गापवर्गगममार्गणेष्ट स धर्मतत्त्वकथनैकपटुस्त्रिलोक्या दिव्यध्वनिर्भवति ते विशदार्थ सर्वभाषा स्वभावपरिणामगुणैः प्रयोजे ऊनिद्रहे मनवपङ्कजपुञ्जकान्ति पारुलसनखमयो पादोपदानि तव यत्र जिनेन्द्रदत्त पद्मानि तत्र विबुधा परिकल्पयन्ति इत्थं यथा तव विभूतिर्भुजिनेन्द्रधर्मोपदे सन्विधो न तथा परस्य यादप्रभाजिनकृतप्रहदान्तकारातादकृतो ग्रगणस्य विकासिनोऽपि च्योतन्मदा विलविलोलकपोलमूलमतभ्रम प्रमरनादविवृद्धकोपं ऐरावताभमिवमुद्धतमापतन्तं द्रष्ट्वा भयं भवति नो भवदाश्रितानं पीनेभुम्भगलदुज्ज्वलशोणितामुक्ताफल प्रकरभूषितभूमिभागक्रमक्रमगतं हरिणाधिपोऽक्रामति क्रमयुगाचलसंस्त्रितं ते कल्पान्तकालपवनो दत्तवानिकल्पं धावानलं ज्वलितमुष्फलमुस्फुलिङ्गं विश्वं चिदत्सुमिव सन्मुखमापतन्तं त्व नाम कीर्तनजलं समयत्यशेषं रक्तेक्षणं समदकोकिलकण्ठनीलं क्रोधो दतं आक्रामति क्रमयुगेन स्वनामनागदमनि हृदि यस्य पुंस वल्गतुरङ्गगजगर्जितभिमनादमाजो बलं बलवतामपि भूपतीनां पोद्धिवा कर्मयुखसिखा पवेद्रं त्व कीर्तनतमयिवा कुन्ताग्रभीनगज शोणितवारिवाहभिगावतारतरणातुरयोध भी भीमे योधे जयं विजित जेय विजितदुर्जय जेयप सात्वत्पादपङ्कजवनाश्रणियो लभन्ते अम्भो निधौ क्षुभितभीषणनक्रचक्र पाठीनपीठभयदोल्मणवाडवार्णु रङ्गतरङ्गशिखरस्थितया न पात्रासं विहाय भवद स्मरणा भ्रजन्ती उद्भूतभीषणजलो शोच्यादशामुपगता च्युतजीविता सा त्वत्पादपङ्कजरजो मृतदिग्धदेहाभृत्या भवन्ति मकरध्वजतुल्यरूपा आपादकण्ठमुरुशृङ्खलवेष्टिताङ्गागाढं बृहन् निगडकोटिनिधृष्टशङ्गा त्वा नाम मन्त्रमनिशं मनुजा स्मरन्त स स्वयं विगतबन्धभया भवन्ति मात दीपेन्द्रमृगराज दवानला हि सङ्ग्राम वा हृदि महोदरबन्धनोतं तस्यासु नासमुपयाति भयम् विेवयस्तावकं स्तवमिमं मतिमानधीते स्तोत्रं त्रजम् तव जिनेन्द्रगुणै निबद्धा भक्त्या मया रुचिरवर्णविचित्रपुष्पां तत्ते जनो यहि यकण्ठगतामजस्त्रं तं मानतुं समुपैति लक्ष्मि तं समुपैति